स्वागतं कुर्मः गुरुगीर्वाणभाषाया त्वदीयं स्वागतं कुर्मः दिनं नो धन्यतमिमेतद् इयं मङ्गलमयी वेला वयं यदि वालिकायेता त्वदीयं स्वागतं कुर्मः महामहनीय मेधावी न काचित् भावना भक्ति न काचित् साधना शक्ति परं श्रद्धा शुभाञ्जलिभिः त्वदीयं स्वागतं कुर्मः किमधिकं ब्रूमहे श्रीमन् निवेदनमे तदैवैकं नो वाला विस्मृतिर्नेया त्वदीयं स्वागतं कुर्मः महामहनीय मेधावी त्वदीयं स्वागतं कुर्मः गुरुगीर्वाणभाषाया त्वदीयं स्वागतं कुर्मः दिनं नो धन्यतमिमेतद् इयं मङ्गलमयी वेला वयं यदि वालिकायेता त्वदीयं स्वागतं कुर्मः महामहनीय मेधावी अस्माकं कृते महतः सौभाग्यस्य अयम् अवसरो वर्तते यत् संजायमानस्य एतावत् कालपर्यन्तं 15 दिवसात्मकस्य अस्माकं संस्कृतमहोत्सवस्य अद्य सम्पूर्तिसत्रमिदं समागतम्। अस्मिन् अवसरे सर्वेषां भवतां भवतीनां च हार्दिकं स्वागतं व्याहरामि। भवन्तः जानन्ति यत् अस्माकं छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य ध्येयम् इदं वर्तते यत् शास्त्र परंपरा वर्धताम् अभिवर्धताम्। अमुं विषयम् उरीकृत्यैव संस्थानमिदं कार्यं कुर्वदस्ति। अद्य अस्माकम् अस्मिन् सम्पूर्तिसत्रे तावत् अस्माकं सर्वेषां कृते महतः सौभाग्यस्य विषयोऽयं वर्तते यदद्य कार्यक्रमस्य सम्पूर्तिसत्रेऽस्मिन् मुख्यातिथित्वेन समुपस्थिताः सन्ति स्वनामधन्याः मूर्धन्यविद्वांसः अस्माकं महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालयस्य सम्मान्याः कुलपतिवर्याः गुरुकल्पाः श्रीमन्तः डॉक्टर शिवशंकर मिश्र महाशयाः तथा च संस्थानस्य अद्यतनीयस्य कार्यक्रमस्य ये अध्यक्षं कुर्वन्तो विराजन्ते अस्माकं संस्थापकवर्याः आचार्याः डॉक्टर नवीन शर्मा महाशयाः छत्तीसगढ़ संस्कृत शिक्षा संस्थानेन समायोजिते अस्मिन् कार्यक्रमे एतेषां तावद् यथा योगदानं वर्तते तदस्माभिः सर्वैरेव उद्यते एव अनुदिनम्। एवञ्च कार्यक्रमस्य विशिष्टातिथयः रायपुरस्थस्य प्रथितस्य विश्वविद्यालयस्य पंडित रविशंकर शुक्ल विश्वविद्यालयस्य ये कुलपतयः ते विशिष्टातिथित्वेन अद्य
वर्तमानाः सन्ति आचार्याः श्रीमन्तः सच्चिदानन्द शुक्ल महाशयाः, अन्येपि अस्माकं सम्मान्याः समेपि संस्थानस्य अधिकारिणः विद्वद्वृन्दाः, तेषु यथा अध्यक्षवर्याः आचार्याः नवीन शर्मा महाशयाः, उपाध्यक्षाः श्रीमन्तः सुरेश चंद्र तिवारी महाशयाः, सचिववर्याः डॉक्टर मनीष शर्मा महोदयाः, संगठन सचिव पदे विराजन्ते आचार्याः मुकेश चौघे महोदयाः एवं वरिष्ठ सदस्यत्वेन आचार्याः मोहन पाठक महोदयाः, शिक्षा समिति निदेशकाः डॉक्टर उपेंद्र कुमार तिवारी महाशयाः, अथ विविध जनपदस्य ये अस्माकं पदाधिकारिणः संयोजकाः सन्ति तेषु श्री हेमंत शर्मा महोदयाः दुर्गतः, आदरणीया श्रीमती उर्मिला महोदया रायपुरस्थः एवंच आदरणीया निशा चंद्रा महोदया खैरागढ़तः, डॉक्टर पूर्णिमा केलकर महोदया, श्रीमन्तः संजय गुप्त महोदयाः रायगढ़तः एवं श्रीमन्तः हेमंत चौगले महोदयाः, आदरणीया निर्मला पांडे महोदयाः, राजेश उपाध्याय महोदयाः, अंकित मिश्र महोदयाः एवं दिलेश्वर पटेल महोदयाः, अन्येपि अस्माकं सर्वे सहयोगिनः अत्र विराजन्ते। सर्वेषाम् अस्मिन् सम्पूर्ति सत्रे अहं हृदयेन हार्दिकं स्वागतं विदधामि एवं कार्यक्रमस्य शुभारम्भाय तावत् पद्येन अहम् आकारयामि मङ्गलाचरणं विधातुं श्रीमन्तं वेदमूर्तिं मयंक पांडेय महोदयं। ते उपस्थिताः सन्ति। आचार्याः प्रणाम आचार्य। अस्तु, पद्येन अहं वच्मि। मांगल्यं सुपरंपरा निगदितं कल्याणदं क्षेमदं विद्या वैभवमाददानमथ वैयाचार्यमेवं विधं श्रीमन्तं हि मयंक इत्यभिहितं पाण्डेयवंशान्वितं कर्तुं यत्र हि मंगलाचरणकं संप्रार्थये सादरम्। आदरणीयाः वेदमूर्तयः प्रार्थ्यन्ते, कृपया तैः कार्यक्रमस्य शुभारम्भाय मंगलाचरणं विधीयताम्। ध्वनि न श्रूयते तो आचार्य जी आरंभ करूं मंगलाचरण। आरभ्यताम्। भवद्भ्यः सर्वेभ्यः विद्वांसेभ्यः गुरुभ्यः च मम नाम मयंक पांडेय। हम छत्तीसगढ़ नगर बिलासपुर नगर से अस्मि। आप सभी के समक्ष मंगलाचरण आरंभ करता हूं मैं। ओम श्री गुरु चरण कमलेभ्यो नमः। गुरु ब्रह्मा गुरु विष्णु गुरु देवो महेश्वर गुरु साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। वर्णानामर्थसङ्घानां रसानां छन्दसामपि मङ्गलानां च कर्तारो वन्दे वाणी विनायको। विना सदा शिवं यो हि संसारं तर्तुमिच्छति समूढो हि महापापी शिवद्वेषी न संशय। वागर्थाविव सम्पृक्तो वागर्थ प्रतिपत्तये जगतः पितरो वन्दे पार्वती परमेश्वरो। हरे ओम आनो भद्राः क्रतवोजं विश्वतो दब्धासो अपरीतास उद्भिदाः। प्रणाम आचार्य जी सभी को। अस्तु, धन्यवादाः। तत्र भवद्भ्यः नमो नमः।
इदानीं मङ्गलाचरणेन कार्यक्रमस्यास्य आरम्भः जायते। अस्माकं यथा परिपाटी एव अस्ति तस्याः पालनम् अस्माभिः कृतम्। अस्तु, एतदनन्तरं समागतानाम् अतिथीनां स्वागतार्थम् एवं कार्यक्रमस्य प्रतिवेदनं च ज्ञापयितुम् अहं पद्येन अनेन आकारयामि। अस्मद्मित्रवर्यं संस्थानस्य सचिवं डॉक्टर मनीष शर्मा महोदयं ते अतिथीनां स्वागतं विधाय कार्यक्रमस्य प्रतिवेदनं च तैः प्रस्तूयते। विद्यावांसस्तु समागता विविधवेद्याब्धेस्तु पारङ्गताः सम्मान्या महती नीयतामुपगता नूनं हि वन्द्यासमे। एतेषां विदुषां विधातुमथ वै सत्स्वागतं मानितं श्रीमन्तं सचिवं मनीष शर्माणं प्रार्थये सादरम्। आदरणीयाः डॉक्टर श्रीमन्तः मनीष शर्मा महाशयाः सचिववर्याः प्रार्थन्ते विदुषां स्वागतं कर्तुं प्रतिवेदनाय च। धन्यवादाः आचार्याः। अद्य पंचदश दिवसात्मक संस्कृत महोत्सवस्य छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानेन आयोज्यमाने अस्मिन् कार्यक्रमे सम्पूर्ति सत्रे अत्र विराजमानाः परमश्रद्धेयाः मुख्यातिथित्वं निर्वहन्तः आचार्याः, अस्माकं गुरुचरणाः आचार्याः श्री शिवशंकर मिश्र महोदयाः, कुलपतयः पाणिनीय संस्कृत वैदिक विश्वविद्यालयस्य एतेषाम् आचार्याणां प्रणतिपुरस्सरम् अत्र अस्मिन् संस्कृत महोत्सवे सम्पूर्ति सत्रे अथ च छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थाने स्वागतम् आचरामः। भवतां स्वागतम् अभिनन्दनं वर्तते। अत्र अस्मिन् कार्यक्रमे आचार्याः महतः सामोदस्य अयं कालः वर्तते। अस्माकं समेषां कृते अद्य अत्र अस्मिन्नेव कार्यक्रमे विराजमानाः आचार्याः कुलपतयः पंडित रविशंकर शुक्ल विश्वविद्यालयस्य रायपुरस्य विशिष्टातिथिरूपेण अत्र अस्माकं समक्षं सन्ति ते आचार्याः प्रोफेसर सच्चिदानंद शुक्ल महोदयाः। अहम् एतेषामपि सश्रद्धं स्वागतम् आचरामि। अस्मिन् कार्यक्रमे पावन पवित्र अस्मिन् पंचदश दिवसात्मक संस्कृत महोत्सवस्य सम्पूर्ति सत्रे भवताम् अभिनन्दनं स्वागतं च वर्तते आचार्याः। इतोपि अस्य कार्यक्रमस्य अथ च छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य अध्यक्षाः आचार्याः परमश्रद्धेयाः श्री नवीन शर्मा महोदयाः अत्र समक्षं विराजमानाः। तेषामपि अत्र स्वागतम् अभिनन्दनं प्रणतिपुरस्सरं व्यनज्मि। भवतामपि समेषाम् अत्र स्वागतं वर्तते। इतोपि अस्माकं छत्तीसगढ़ राज्यस्य अन्येपि तत्तत् स्थानेभ्यः कोणेभ्यः विराजमानाः ये सन्ति तेषां समेषाम् अत्र स्वागतं व्याहरामि। यथा खैरागढ़ संगीत विश्वविद्यालयतः विराजमाना अत्र मातृकल्पा स्मदीया डॉक्टर पूर्णिमा केलकर महोदया, अन्येपि ये आचार्याः सन्ति तेषां समेषां स्वागतं व्याहरामि। संस्कृत अनुरागिणामपि श्रोतृवर्याणामपि छात्राणामपि समेषां स्वागतं पौनः पौन्येन अत्र वितनोमि। धन्यवादाः। अथ च अत्र भवन्तः जानन्त्येव पंचदश दिवसात्मक संस्कृत महोत्सवस्य अयं कार्यक्रमः श्रावण शुक्ल प्रतिपदा तिथितः श्रावण शुक्ल पूर्णिमां यावत् इत्युक्ते पाक्षिकमेकम् अयं पंचदश दिवसात्मक संस्कृत महोत्सवः प्राचलत्। अस्मिन् संस्कृत महोत्सवे देशस्थ कोणेभ्यः विश्वविद्यालयेभ्यः समेपि विद्वांसः अत्र आभासिक पटले समागत्य स्वकीयं व्याख्यानं
अथ च विषयं समुपस्थापितवन्तः। तादृशाः आचार्याः यथा संस्कृते नवाचारः डीडी न्यूज़ इत्यतः नारायणदत्तमिश्रमहोदयाः, अन्येऽपि संस्कृतानुरागिणः काशीस्थशास्त्रार्थपरम्परापि अत्र समागता, तत्रापि उत्तरपदत्वे चापदादिविधौ इत्यादि विषयेषु बहुधा व्याख्यानं काव्यपाठनं च परिजातं। विविधशास्त्रेषु तत्र चर्चा परिचर्चापि जाता। इतोपि छात्राणां कृते विशेष ध्येयवाक्य प्रतियोगिता, स्तुति प्रतियोगिता अथ च प्रश्न मंच प्रतियोगिता, शब्दकोश भंडार प्रतियोगिता इत्यादयः प्रतियोगिताः अत्र समागताः संजाताश्च। तस्मात् वयम् एतत् सर्वम् अत्र अतिथिनां पुरस्सरं प्रस्तूयते। एतत् सर्वं कार्यक्रम विविध अत्र अस्मिन् संस्कृत महोत्सवे अधुना इतोपि समेषां छात्राणां मनसि उल्लासः वर्तते, यतो हि तेषां पुरस्कारस्य उद्घोषणा अपि कर्तव्या। तस्मात् सर्वेभ्यः आचार्येभ्यः छात्रेभ्यश्च शुभकामनां प्रदाय अत्र विरमामि। धन्यवादः। तावत् अभिनन्दनं प्रतिभागिनाम्। एवमेव सर्वे संस्कृत महोत्सवे तावत् मनसा संयुक्ताः भवन्तु अनुदिनम् इति कामनया सर्वेषां भूयो भूयः अभिनन्दनं विधीयते अस्माभिः। अत्र पुनः एकं तावत् संस्थानस्य अस्य कृते पूर्वं लघुगीतम् अभिहितं, यतो हि प्रतिज्ञासूत्रस्यापि पाठः मन्ये करणीयः आसीत्, तदिदानीं स्मरणे न समागतः। तर्हि गीतेनैकेन तावत् अहम् इदानीं विधाय वन्दनं, ततः अस्माकं ये अतिथयः सन्ति तान् प्रार्थयामि। संस्कृतं संस्कृतिं चोन्नयत् सर्वदा, शास्त्र संरक्षणे तत्परं शोभनं, प्रान्त अस्मिन् सुदिव्ये सदैवं हिनो, राजतामेवमेतत् सुसंस्थानकम्, ज्ञानदीपं समुज्ज्वालयत् सर्वदा, संस्कृतस्य प्रचारं प्रकुर्वन् मुदा, शिक्षणं संस्कृतं संस्कृतिं पालयत्, वर्धतामेवमेतत् सुसंस्थानकम्, वेद वेदांत शास्त्राणि संरक्षयत्, भारतीयां सुरीतिं हि संवर्धयत्, बालवृद्धान् समान् शिक्षयत् सर्वदा, सेव्यतामेवमेतत् सुसंस्थानकम्, राजतामेवमेतत् सुसंस्थानकम्। पुनश्च सर्वेभ्यः धन्यवादाः। इदानीं यथा विदितमेव तत्र भवद्भिः सर्वैः यत् कार्यक्रमस्यास्य अस्माकं ये विशिष्टातिथयः सन्ति, विश्वप्रथितस्य पंडित रविशंकर शुक्ल विश्वविद्यालयस्य रायपुरस्थस्य ये सम्मान्याः कुलपतिवर्याः, प्रेष्ठाः अत्यन्तं विद्वांसः डॉक्टर श्रीमन्तः सच्चिदानंद शुक्ल वर्याः, ते पद्येनानेन मया प्रार्थ्यन्ते स्वकीयं वचः विधातुम् आशीर्वचांसि च दातुं सादरं प्रार्थ्यन्ते। कौलपत्यं बिभर्ति वैराजधान्यां हि यः सच्चिदानन्दनामा सुधीः, कौलपत्यं बिभर्ति वैराजधान्यां हि यः सच्चिदानन्दनामा सुधीः, विश्वविद्यालयस्यास्ति शोभाकरो वर्तते नश्चयो वै विशिष्टातिथिः, वर्तते नश्चयो वै विशिष्टातिथिः। एतादृशाः विद्वांसः कुलपतिवर्याः आदरणीयाः डॉक्टर श्रीमन्तः सच्चिदानंद शुक्लवर्याः सादरं प्रार्थ्यन्ते तेषाम् उद्बोधनाय। धन्यवाद आचार्य जी। सादर प्रणाम जी।
नमस्कार। आप सब लोगों को सादर नमस्कार। और छत्तीसगढ़ संस्कृत शिक्षा संस्थानम इनके द्वारा जो संस्कृत उत्थान के लिए जो प्रयास किए जा रहे हैं और जिस ग्रेड का मैंने ये देखा कार्यक्रम मुझे वाकई बहुत अच्छा लगा। निश्चित रूप से आपके संस्कृत निष्ठ कार्यक्रम के लिए मैं थोड़ा ऑड्स मैन आउट हूँ, लेकिन इसमें कोई दो राय नहीं है कि बचपन में संस्कृत से विशेष प्रेम रहा और संस्कृत मेरा प्रिय विषय रहा। सबसे पहले तो जितने भी प्रतिभागी गण हैं जिन्हें आज पुरस्कार की घोषणा की गई है, मैं देख रहा था कि उसमें बहुत सारे ऐसे भी हैं जो कम आयु के प्रतिभागी हैं। आप सबको मेरी तरफ से बहुत बहुत बधाई कि एक प्रतिष्ठित पुरस्कार आप सबको प्राप्त हो रहा है। और मुझे लगता है कि संस्कृत एक ऐसा विषय है जिसे आज के परिप्रेक्ष्य में बहुत ज़्यादा आवश्यकता है। अगर भारत को विकसित भारत बनाना है तो इस बात की बहुत आवश्यकता है कि संस्कृत को हम जो है वो अन्य विषयों से किसी भी प्रकार से जोड़ें। मुझे लगता है कि आज भी अगर हम संस्कृत को विभिन्न विषयों जैसे टेक्नोलॉजी से, कोर साइंस से या जो आपके सोशल साइंसेस के सब्जेक्ट हैं उनसे अगर हम जोड़ते हैं तो हजारों की संख्या में ओरिजिनल रिसर्च के टॉपिक्स हमको वहां से प्राप्त होंगे। जी, प्रणाम करता हूँ। समापन समाप्ति चल रहा है। भारत सरकार भी कुछ न कुछ कार्य कर रही है। थोड़ा सा जुड़ जाते हैं आप, वो अध्यक्ष महोदय या कहीं पर हैं युद्ध स्तर पर उसका तो जुड़ नहीं पाए हैं और संकलन का कार्य तो बस अंतिम में दोनों कुलपति आए हुए हैं। ये बहुत ही आवश्यक है कि हमारा जो ज्ञान का में दो शब्द आप धन्यवाद कर दीजिएगा। मतलब उसके कुछ अंश जो हमको समझ में आते हैं वो आधुनिक विज्ञान दोनों कुलपति मैं आपको व्हाट्सएप में भेजा हूं। अगर आप सबको याद हो तो गणित में जीरो का जो कंसेप्ट है, शून्य का जो कंसेप्ट है ना, वो भारतवर्ष ने दिया। इसके अलावा तमाम ऐसे सिद्धांत हैं जो हमारे संस्कृत जो लिटरेचर्स हैं उसमें उपलब्ध हैं, जिसमें ग्रहों की स्थिति, जिसमें जो न्यूटन्स लॉ हम बोलते हैं, साइंस के लोग इसको समझते होंगे, वो सारी चीज़ें उसमें हैं। यहाँ तक कि जो वैमानिकी और जो रॉकेट टेक्नोलॉजी है उसका भी कहीं ना कहीं हमारे पुरातन शास्त्रों में वर्णन है। और उस टेक्नोलॉजी को सीखने के लिए आज की तारीख में विदेशी विश्वविद्यालय बहुत तेज़ी से हिंदी और संस्कृत के विभाग अपने यहाँ प्रारंभ कर रहे हैं। इसमें भी जर्मनी काफ़ी अग्रणी है और इवन चाइना भी आज की तारीख में इस तरीके के विभाग को प्रारंभ करके और भारतीय ज्ञान का अध्ययन करने में विश्वास रख रहा है। निश्चित रूप से आपका जो ये प्रयास है वो प्रशंसनीय है और संस्कृत की महत्ता को देख करके और आज के परिप्रेक्ष्य में संस्कृत को अन्य विषयों के साथ जोड़ने की जो ज़रूरत है उसको देखते हुए हमने अपने विश्वविद्यालय में भी एक केंद्रीय संस्कृत विश्वविद्यालय के माध्यम से एक संस्कृत का डिप्लोमा पाठ्यक्रम प्रारंभ किया है। और सारे छात्रों को, जो भी हमारे यहाँ स्नातकोत्तर के छात्र हैं, उनको ये फ्रीडम दी गई है कि आप अपना जो स्नातकोत्तर पाठ्यक्रम है उसके साथ साथ संस्कृत का डिप्लोमा पाठ्यक्रम भी कर सकते हैं। और यूजीसी भी जो डुअल डिग्री कोर्स है उसकी वकालत कर रही है आज की तारीख में। जो नई जनरेशन है वो इतनी सक्षम है कि एक से ज़्यादा विषयों का एक साथ वो एक समय में अध्ययन कर सकते हैं। नियमों में ढील दी है यूजीसी ने सिर्फ इसी वजह से कि हम भारतीय ज्ञान परंपरा और जो प्राचीन हमारी परंपराएं हैं उनको हम आज की पीढ़ी के सामने ले आ सकें और यह आज की पीढ़ी महसूस कर सके कि हमारी जो ज्ञान परंपराएं हैं वो कितनी श्रेष्ठ थीं और आज भी उस श्रेष्ठ जो ज्ञान कोश है उसमें से जो भी श्रेष्ठ है उसको लेकर के जो रिसेंट रिसर्चेस हैं उसमें समावेश करें। और निश्चित रूप से हमें लगता है कि कुछ क्रांतिकारी परिवर्तन अवश्य होंगे। आप सबने मुझे इस कार्यक्रम के लिए
विशिष्ट अतिथि के रूप में याद किया और जोड़ा, मैं वाकई दिल से आभारी हूँ। मैं पिछला जो आपका उद्घाटन समारोह था उसके लिए भी मैंने आपसे वादा किया था कि मैं रहूँगा, लेकिन आकस्मिक रूप से व्यस्तता होने के कारण मैं उस समय नहीं जुड़ पाया। लेकिन मेरी समस्त शुभकामनाएं हैं और मेरे स्तर से, विश्वविद्यालय के स्तर से अगर संस्कृत के उत्थान के लिए कोई भी प्रयास ऐसा हो जो कि सकारात्मक हो, तो मैं हमेशा और हमारा विश्वविद्यालय हमेशा उसके लिए तत्पर रहेगा। आप सबका बहुत बहुत आभार और जो विजेता छात्र हैं उन सबको बहुत सारी शुभकामनाएं और आशीर्वाद। बहुशः धन्यवादाः आदरणीयाः विशिष्टातिथिवर्याः। भवताम् उपस्थित्या एव वयं धन्यताम् अनुभवामः एवं भवताम् आशीर्वचांसि तथा मंगलमयोपदेशाः अपि लब्धाः अस्माभिः यत् संस्कृतस्य तावत् आधुनिक विद्याभिः सह प्रायोगिक विद्याभिः सह कथं समायोजनं विधाय संस्कृतस्योत्थानं करणीयम्, अस्मिन् विषये भवन्तः अतीव उत्तमं मार्गदर्शनं कृतवन्तः इति कृत्वा भवतां तावत् बहुशः अभिनन्दनम् एवं वन्दनं वर्तते। धन्यवादाश्च सन्ति। इदानीम् अस्माकं परम सम्मान्याः, यथा अहं पूर्वम् उक्तवान्, कार्यक्रमस्य अस्य मुख्यातिथिरूपेण वर्तमानाः गुरुवर्याः विविध विद्याविचक्षणाः डॉक्टर शिवशंकर मिश्र महोदयाः, ये महर्षि पाणिनि संस्कृत वैदिक विश्वविद्यालयस्य कुलपतिवर्याः सन्ति, कुलपति पदं विभूषयन्तः विराजन्ते। तान् अहम् आकारयामि उद्बोधनार्थं पद्येन अनेन। सम्पूज्यस्य विभोरसावथ महाकालस्य पूरस्तिया, महाकालस्य उज्जयिनी। सम्पूज्यस्य विभोरसावथ महाकालस्य पूरस्तिया, तत्रेड्यस्य महर्षि पाणिनि मुनेर् नाम्नस्तु संस्थानके। यः पूज्यैर्विविधैर्गुणैः कुलपतिः सह यत्र चास्मत्प्रियः, सम्मान्य शिवशंकरो गुरुवरो मुख्यातिथिराजते। सम्मान्य शिवशंकरो गुरुवरो मुख्यातिथिराजते। हार्दिकं स्वागतम् आदरणीयाः गुरवः, प्रणति पुरस्सरं भवताम् अभिनन्दनम्। नमस्काराः, श्रूयते ध्वनिः? आमाम् आयाति। ओम नमः श्रीमत्परमहंसा स्वादित चरण कमल चिन्ह मकरंदाय भक्तजन मानस निवासाय श्री रामचंद्राय। नमोस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै। नमोस्तु रुद्रेन्द्रयमानिलेभ्यो नमोस्तु चंद्रार्कमरुद्गणेभ्यः। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुं च प्रणमामि पुनः पुनः। सर्वेभ्यः सादरं नमस्काराः। छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानेन समायोजितस्य पंचदश दिवसात्मकस्य संस्कृत महोत्सवस्य प्रवर्तते इदानीं सम्पूर्तिसत्रम्। अस्मिन् सम्पूर्तिसत्रे सत्राध्यक्षरूपेण सभाध्यक्षरूपेण अस्माकं मध्ये विराजन्ते आचार्याः नवीन शर्मा महाभागाः, अध्यक्षाः छत्तीसगढ़ संस्कृत सेवा संस्थानस्य। एवमेव विशिष्टातिथिरूपेण येषाम् अत्यन्तं सारगर्भितम् उद्बोधनं सद्यः एव अस्माभिः श्रुतं पंडित रविशंकर शुक्ल विश्वविद्यालयस्य श्रद्धेयाः कुलपतयः आचार्याः सच्चिदानंद शुक्ल महाभागाः, कार्यक्रमस्य संयोजकाः, कार्यक्रमस्य सञ्चालकवर्याः, अथ च अस्मद् अनुजकल्पाः डॉक्टर मनीष शर्मा महोदयाः, अन्ये समेपि संस्कृतानुरागिणः बान्धवाः मित्राणि भगिन्यश्च। महतः प्रमोदस्यायं प्रसङ्गः यद् अद्य समग्रे भारते, न केवलं भारते अपितु विश्वस्मिन् विश्वे यत्र भारतीयाः विराजन्ते सर्वेपि
अद्य संस्कृतदिवसम् अत्यन्तम् उत्साहतया आयोजयन्ति। संस्कृतदिवसस्य अस्मिन् अवसरे अस्मिन् पर्वणि रक्षाबन्धन पर्वणः अपि विद्यते नितान्तं महत्त्वं। समग्रे देशे तावत् संस्कृतानुरागिभिः अस्य दिवसस्य महता उत्साहेन आयोजनं क्रियते। वस्तुतः अयमस्ति दिवसः संस्कृतस्य कथम् उन्नतिः भवेत्, संस्कृतस्य कथं प्रचारः प्रसारः भवेत्, संस्कृतस्य कथं तावद् अग्रे संस्कृतस्य तथा प्रचारः भवतु यत् समग्रेपि भारतीयाः समेपि भारतीयाः संस्कृतं पठन्तु, तादृशं किमपि वातावरणं भवेत्, जन मध्ये संस्कृतस्य प्रचारः प्रसारः भवेत्। तदर्थं छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्था निरन्तरं यत्नं करोति। तस्य यत्नस्य परिणामोऽपि दृश्यते। अनेके जनाः संस्कृतेन सारल्येन संस्कृतभाषायां सारल्येन वदन्तः दृश्यन्ते। वस्तुतः इदानीं वयम् अत्यन्तं सौभाग्यशालिनः यत् सर्वेषु विश्वविद्यालयेषु प्रायः भारतीय ज्ञान परंपरायाः चर्चा प्रचलति। सर्वत्र भारतीय ज्ञान परंपरायाः इदानीम् अध्ययनम् अध्यापनं प्रचलति। आधुनिकेष्वपि विश्वविद्यालयेषु कुत्रचित् भारतीय ज्ञान परंपरा विषयकः पाठ्यक्रमः, कुत्रचित् च हिंदू अध्ययन पाठ्यक्रमः, उभयोः समाना एव प्रकृतिः। तत्र इदानीं संस्कृतस्य अध्ययनं हिंदू अध्ययन माध्यमेन अथ भारतीय ज्ञान परंपरा माध्यमेन वस्तुतः संस्कृतस्य एव अध्ययनं प्रचलति। यथा यदा भारतीय ज्ञान परंपरा विषये चिन्तयामः तदा तत्र मूले संस्कृतमेव। संस्कृतं विना का नाम भारतीय ज्ञान परंपरा। भारतीय ज्ञान परंपरायाः मूले संस्कृतमेव अस्ति। हिंदू अध्ययन इति विषये मूले संस्कृतमेव अस्ति। इदानीं राष्ट्रीय शिक्षा नीतौ एवं तावद् निर्णयः आगतः अस्ति यद् यान्यपि शास्त्राणि सन्ति, ये विषयाः सन्ति, भवतु नाम कामं तद् वनस्पति विज्ञानं वा भवतु, कामं तद् प्राणि विज्ञानं वा भवतु, कामं तद् भौतिक विज्ञानं भवतु, कामं तद् इतिहास विषयः भवतु, अर्थशास्त्र विषयः वा भवतु, सर्वत्र तन्मूले संस्कृतम् अस्ति। इदानीम् एषा चर्चा प्रचलति। समेषां कृते तावद् शास्त्रस्य वनस्पति विज्ञानस्य मूलं संस्कृते विराजते, भौतिक विज्ञानस्य मूलमपि संस्कृते विराजते। एवम् इदानीम् अपेक्षते समेषां कृते भारतीयानां कृते आवश्यकता अस्ति यत् संस्कृतस्य अध्ययनं सर्वेपि कुर्वन्तु। एतत् दायित्वं केवलं संस्कृताध्यापकानां संस्कृतछात्राणामेव नास्ति, अपितु यः कश्चन अपि भारतीयः अस्ति, यः कश्चन अपि स्वीकरोति यद् अहं भारतीयोऽस्मि, तर्हि तस्य कृतेपि एतद् आवश्यकम् अस्ति यत् सोऽपि संस्कृतं विजानीयात्, सोऽपि संस्कृतम् अवश्यं पठतु। यतः यावत् पर्यन्तं संस्कृतं न पठिष्यति तावत् पर्यन्तं भारतस्य स्वरूपमपि न अवगन्तुं सक्षमो भविष्यति। भारतस्य परिचयः अपि संस्कृतेनैव ज्ञायते। उत्तरं यत् समुद्रस्य हिमाद्रेश्चैव दक्षिणं वर्षं तद् भारतं नाम भारतीयस्य सन्ततिः। भारतस्य इतिहास ज्ञानम् अपेक्षते। भारतस्य भूगोलं यदि ज्ञातुं वाञ्छामः, भारतस्य ज्ञान विज्ञानं यदि ज्ञातुम् इच्छामः, भारतस्य तावद् यद् ज्ञानवैभवम् अस्ति तद् ज्ञातुम् इच्छामः चेत् तदर्थं संस्कृतमेव एकमात्रम् अस्माकं साधनं। यतः वेदस्य भाषा संस्कृतमस्ति, पुराणानां भाषा संस्कृतमेव अस्ति, भारतीय दर्शनस्य भाषा संस्कृतमस्ति, रामायणस्य भाषा संस्कृतमस्ति, महाभारतस्य भाषा संस्कृतमस्ति। किमधिकं भारते यत् किमपि लिखितम् अस्माकं पूर्वजैः आचार्यैः तत् सर्वं संस्कृते एव विद्यते। अतः उच्यते यत् विना वेदं विना गीतां विना रामायणीं कथां विना कविं कालिदासं भारतं भारतं नहीं। यदि वेदं न जानीमः, यदि गीतां न जानीमः, यदि रामायणं न जानीमः, तदा वस्तुतः वयं भारतमपि न जानीमः। भारतम् अवबोद्धुं, भारतं परिज्ञातुं संस्कृतम् आवश्यकम् अस्ति समेषां कृते। संस्कृतम् इयम् अस्ति अस्माकं प्राचीनतमा भाषा इति तावत् एतस्य एकं स्वरूपं। परञ्च प्राचीना सदपि
इयं भाषा इदानीमपि अत्यन्तम् अधुनातमा भाषा अपि विद्यते। अत्र अस्यां भाषायां सर्वं प्राप्यते, सकलमपि ज्ञानं संस्कृते विराजते। श्रद्धेयैः विशिष्टातिथि महाभागैः यद् उक्तं यद् भारत सर्वकारेण ज्ञान भारतम इति मिशन माध्यमेन पूर्वं यद् एनएमएम आसीत्, राष्ट्रीय पाण्डुलिपि मिशन, तदिदानीं ज्ञान भारतम इति रूपेण कार्यं करोति। ज्ञान भारतम इति माध्यमेन भारते यावन्तः अपि पाण्डुलिपि ग्रन्थाः सन्ति, यावन्तः अपि पाण्डुग्रन्थाः सन्ति, तेषां समेषां ग्रन्थानां डिजिटल कार्यं प्रचलति। समेषां ग्रन्थानां डिजिटल कार्यं कृत्वा तस्य प्रकाशनं कुर्मः, तस्य तावत् सम्पादनं कुर्मः। यथा अस्माकं ये पूर्वजाः आचार्याः आसन्, तैः बहु किमपि लिखितं, तैः बहु किमपि प्रोक्तं, तेषां बहुविधं साहित्यम् इदानीमपि प्रकाशन योग्यं विद्यते। पाण्डुग्रन्थेषु तेषां विरचिताः ग्रन्थाः इदानीमपि तावद् प्रतीक्षन्ते अनुसन्धानपरायणान् छात्रान्। ग्रन्थाः प्रतीक्षन्ते यत् कश्चन अन्वेषकः आगत्य तावत् तस्य ग्रन्थस्य प्रकाशनं कुर्यात्। इदानीं भारत सर्वकारस्य मन्ये अयं समयः संस्कृतस्य कृते स्वर्णकालः। सर्वत्र इदानीं समग्र भारते संस्कृतस्य चर्चा प्रचलति, भारतीय ज्ञान परंपरायाः प्रचलं चर्चा जायते, हिंदू अध्ययन इति विषयस्य चर्चा जायते। अतः एतद् अत्यन्तं प्रासंगिकम् अस्ति। छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानेन यत् कार्यं कृतं 15 दिवसात्मकः अयं संस्कृत महोत्सवः समायोजितः, तदत्यन्तं तावद् श्लाघ्यतमः विद्यते। यतः एवं विधेषु कार्यक्रमेषु अनेके छात्राः प्रतिभागिरूपेण भागं गृह्णन्ति, भागं स्वीकुर्वन्ति। स्पर्धया किं भवति? स्पर्धया विद्या प्रवर्धते, स्पर्धया वर्धते विद्या इति वचनं प्राप्यते। स्पर्धा माध्यमेन छात्राणां मनसि या स्पर्धा भावः उदेति, तेन किं भवति? संस्कृतस्य विकासः जायते, संस्कृतस्य प्रचारो भवति। अस्माभिरपि संस्कृत भारती माध्यमेन अखिल भारतीय शलाका परीक्षा आयोज्यते प्रतिवर्षं 10 विषयेषु अखिल भारतीय शलाका परीक्षा आयोज्यते। तत्र 10 विषयेषु बहवः छात्राः 10, 20, 30 वा छात्राः आयान्ति, एकमेकं ग्रन्थं समग्रं कण्ठस्थीकृत्य आयान्ति। तदा एवं भूतेन परीक्षा कार्यक्रमेण छात्राणां ज्ञानवर्धनं जायते, छात्राणां तावद् प्रवृत्तिः अपि वर्धिता भवति। अतः अद्य संस्कृत दिवसोपलक्ष्ये अयं यो हि कार्यक्रमः आयोजकैः आयोजितः, तदत्यन्तं लोकहितकारकं विद्यते, समेषां छात्राणां कृते ज्ञानवर्धकं विद्यते। एतेन छात्राः प्रेरिताः भविष्यन्ति। अस्माकं कृतेपि तावद् पुनरेकवारं संस्कृतस्य मंथनं कर्तुं, संस्कृतस्य चिन्तनं कर्तुं प्रेरणा मिलिष्यति। अहं तावद् नाधिकम् उक्त्वा अस्मिन् कार्यक्रमे ये तावद् समागताः, विशेषतः छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य समेपि पदाधिकारिणः, यतः समेषां कस्मिंश्चिदपि कर्मणि यदा वयं किमपि कार्यं कुर्मः, यदि तत् कार्यं 5-10 दिवसात्मकः अस्ति चेत् तर्हि बहु समयः अपेक्षते, बहु जनाः अपेक्षन्ते। समेपि जनाः मिलित्वा अयं कार्यक्रमः तावद् सम्पूर्ति कार्यक्रमरूपेण समायोजितः इति महते मोदाय अत्यन्तं तावत् प्रसन्नतायै परिकल्पते। अहम् एकवारं सर्वान् अस्मिन् कर्मणि संलग्नान् जनान् नमस्कृत्य, विशेषतः तावद् मनीष शर्मा महोदयं धन्यवादं विज्ञाप्य, अन्यान् सर्वान् यथायथं प्रणिपत्य अहं पुनरेकवारं सर्वान् जनान् अभिवन्द्य अत्रैव विरमामि। समेषां कृते धन्यवादः, नमस्कारः, नमो नमः। बहुशो धन्यवादाः गुरुवर्याः। भवतां माङ्गल्येन वचसा धन्याः वयं। भवद्भिः अतीव सम्यक् मार्गदर्शनं कृतम्, एवं भवद्भिः यदुक्तं कथम् एतावत् बृहत्तमस्य कार्यक्रमस्य संयोजनं भवति, एवं
कियती आवश्यकतापि अस्ति। एतेन संस्कृतेः संस्कृतस्य च महत्त्वं वर्धमानं भवति। यतोहि 5-10 दिवसात्मकः कार्यक्रमः अस्माभिः समायोजितः। अत्र मन्ये याः योजनाः सञ्जाताः, ये मध्ये मध्यं यथा समयम् अधिकृत्य समागताः, सर्वेषाम् अभिनन्दनं तु अस्ति एव, किन्तु तावत् महान्तं परिश्रमम् उरीकृत्यैव एतादृशः कार्यक्रमः तावत् भवितुं शक्नोति इति निश्चप्रचं सत्यमेव। अथ च भवद्भिः सदृशाः विद्वांसः यद् अत्र समागत्य अस्मान् उपदिष्टवन्तः, मुख्यातिथिरूपेण भवन्तः समागत्य समयं दत्तवन्तः इति कृत्वा भवद्भ्योऽपि तावद् हृदयेन धन्यवाद वचांसि। एवम् अग्रे सारयन् कार्यक्रमम् अहम् अद्य अध्यक्षीयोद्बोधनाय तत्प्रतिनिधिरूपेणैव उपस्थितान् अस्माकं संस्थानस्योपाध्यक्षवर्यान् श्रीमतः सुरेशचन्द्र तिवारी महाशयान् प्रार्थयामि, कृपया तैः अत्र उद्बोधनं विधीयताम्। आदरणीयाः तिवारीवर्याः। नमो नमः। नमांसि। संपूर्ण देश भर से उपस्थित संस्कृत के महान महान अध्येता आचार्यगणों को मेरा प्रणाम और उन्हें हृदय से साधुवाद। ये छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थान द्वारा आयोजित संस्कृत महोत्सव का यह पाक्षिक कार्यक्रम आज अपने उत्कर्ष पर है, समापन पर है। तो इस समापन महोत्सव में संस्थान की ओर से मैं सभी देश विदेश से इस महोत्सव में जुड़े हुए समस्त आचार्य जनों का हृदय से अभिनंदन करता हूँ, साधुवाद देता हूँ, आभार प्रकट करता हूँ। बड़ा ही सघन, सुंदर और बौद्धिक कार्यक्रम इन 15 दिवसों में ये संपन्न होने जा रहा है। हमारे विशिष्ट अतिथि रायपुर विश्वविद्यालय तथा बिलासपुर विश्वविद्यालय के माननीय कुलपति महोदय तथा उज्जैन और बनारस विश्वविद्यालयों से जुड़े हुए आचार्य जनों का मैं आभार व्यक्त करता हूँ। उनका नमन करते हुए अनुरोध भी करता हूँ कि जैसे उन्होंने इस सत्र में संस्थान के सभी कार्यक्रमों में अपना योगदान किया है, इसी प्रकार वे भविष्य में भी इस कार्यक्रमों को अपना सहयोग प्रदान करेंगे। प्रदेश भर से जो स्पर्धी छात्र आए, प्रतियोगिताओं में जिन्होंने भाग लिया, उन सभी के प्रति मैं अत्यंत उत्साहित हूँ। बड़े ही सुंदर मनोयोग के साथ छात्रों ने प्रतियोगिताओं में भाग लिया। संस्कृत यह संपूर्ण मानव जाति के लिए एक गरिमा और संपूर्ण विकास के लिए बहुत आवश्यक है। जैसा अभी हमारे महोदय डॉक्टर साहब बता रहे थे कि बिना संस्कृत के तो किसी भी मनुष्य को सुसंस्कृत नहीं कहा जा सकता। वह तो असंस्कृत ही होगा ना, यदि उसे संस्कृत का बोध नहीं है। हमारे संपूर्ण धार्मिक ग्रंथ मूलतः सब संस्कृत में ही है। भारतीय सनातन धर्म को समझने के लिए, उस पर चलने के लिए हमें मूलतः सुसंस्कृत होना ही पड़ेगा।
और संस्कृत भाषा की उपादेयता क्या, इसे देवनागरी देव भाषा कहा गया है। तो अभी उपस्थित सभी जनों को मैं अपने संस्थान के पदाधिकारी जनों का भी हृदय से आभार और उन्हें धन्यवाद व्यक्त करना चाहूँगा। खास तौर पर खैरागढ़ विश्वविद्यालय से आई हुई हमारी दीदी, उनका भी बड़ा साधुवाद है। संस्थान की ओर से हम उन्हें आभार व्यक्त करते हैं उनके प्रति, और सदैव वो संस्थान के कार्यक्रमों में बढ़ चढ़ करके हमारा मार्गदर्शन करती आई हैं। मैं उन्हें भी नमन करता हूँ। इसी प्रकार से हमारे संस्थान के अध्यक्ष महोदय आज किन्हीं कारणों से अभी उपस्थित न हो पाए हों, तब भी उनका बहुत बहुत बड़ा ऋण है हम सब सदस्यगणों पर। उनके मार्गदर्शन पर हमारे आदरणीय परम स्नेही मनीष जी, मुकेश जी, इन सब का जो है भगीरथ प्रयास है, जो यह समारोह इतने अच्छे ढंग से 15 दिनों तक बड़े अनवरत ढंग से यह कार्यक्रम चल रहा है, भविष्य में भी चलते रहेगा। मैं अपनी वाणी को इन्हीं शब्दों के साथ विश्राम देता हूँ। सभी का मैं हृदय से धन्यवाद करते हुए, सबको साधुवाद देते हुए अपनी वाणी को विश्राम देता हूँ। जय जय सीताराम। बहुशः धन्यवादाः आदरणीयाः उपाध्यक्षवर्याः। भवन्तः अतीव सम्यक् अस्मान् सर्वान् समुद्बोधितवन्तः। भवतामपि आशीर्वचोभिः सह कार्यक्रमः अयं तावत् अतीव कुशलरूपेण सम्पन्नतामगात्। इदानीं च अस्माकं ध्येयमेतदेव स्यात् यत् संस्कृतस्य कथं प्रचारः प्रसारश्च भवेत् सर्वत्र, तदर्थं संकल्पेन तावत् विशिष्य संकल्पपुरस्सरं कार्यं करणीयं वर्तते अस्माभिः सर्वैः। एतावता कार्यक्रमोऽयं सम्पन्नतां गच्छति। अत्र समागतानां विदुषः तावत् विदुषः प्रति धन्यवादान् विज्ञापयितुम् अस्माभिः सादरं प्रार्थ्यन्ते। अस्माकं संस्थानस्य तावत् शिक्षा समितिः निर्देशकाः डॉक्टर रूपेन्द्र कुमार तिवारी महाशयाः पद्येन अनेन अहम् आकारयामि। आदरणीयाः, धन्यवादं वचो वक्तुमेवं पुनः सत्सदस्योऽस्मदीयो बुधः प्रार्थ्यते। तत्र मान्यो हि रूपेन्द्र नामा ह्यसौ वन्द्यते प्रेम पूर्वं समायातुषः। धन्यवादाय निवेदयामि आदरणीयान् रूपेन्द्र कुमार तिवारी महाशय। म्यूट् उद्घाटयन्तु। सानन्दमानन्दवने वसन्तम् आनन्दकन्दं हतपापवृन्दम् वाराणसीनां थमनाथनाथं श्रीविश्वनाथं शरणं प्रपद्ये। नमः सभाभ्यः सभापतिभ्यश्च विविध शास्त्रेषु निष्णाताः अभ्यागताः आचार्याः भवतां समेभ्यः धन्यवादाः। अद्य मोमुद्यते मे मनः अथ च वयं हर्षामहे यत् अस्माकं छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानेन आयोज्यमानः 15 दिवसात्मक संस्कृत महोत्सवः अद्य सम्पूर्तिं प्रति गच्छति। अस्यां सभायाम् अथ च अस्मिन् कार्यक्रमे विराजमानाः सन्ति
अत्यंत सरल हृदयाः भारतीय संस्कृति धुरंधराः महाकाल नगरिस्थ पाणिनीय संस्कृत वैदिक विश्वविद्यालय उज्जैनी मध्य प्रदेशात् समागताः सन्ति। विविध शास्त्रेषु निष्णाताः आचार्याः अस्माकं समादरणीयाः श्रीमन्तः धीमन्तः शिवशंकर मिश्र कुलपतिवर्याः सन्ति। एतेभ्यः भूयांसि नमांसि तथा च कार्तज्ञं बिभर्मि। अथ च भूयो भूयः मुहुर्मुहुः धन्यवादान् वितनोमि। भवन्तः अहर्निशं संस्कृत विकासाय कथं संस्कृतं तकनीकी भाषा भवेत् अथ च संस्कृतं कथं अन्ताराष्ट्रीय भाषा भवेत् इत्यस्मै अहर्निशं कार्यरताः सन्ति। एतेभ्यः अपि भूयो भूयः धन्यवादान् वितनोमि। अस्तु, इतः परम् अस्माकं रायपुरात् ये आचार्याः सन्ति नैकेषु शास्त्रेषु कृतभूरि परिश्रमाः विशिष्टातिथयः पंडित रविशंकर शुक्ल विश्वविद्यालय रायपुरात् समागताः सन्ति। आचार्याः श्रीमन्तः धीमन्तः सच्चिदानंद शुक्ल कुलपतिवर्याः एतेभ्यः अपि भूयो भूयः नमांसि धन्यवादान् च वितनोमि। ततः परम् अस्माकं छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य धूरी रूपेण विराजन्ते अस्माकं अद्यतनस्य सभाध्यक्षाः अथ च आजीवनम् अध्यक्षाः वर्तन्ते अस्माकं ज्येष्ठाः आचार्याः परं नैयायिकाः न केवलं न्याये अपितु नैकेषु शास्त्रेषु निष्णाताः सन्ति। अस्माकं श्रीमन्तः धीमन्तः नवीन शर्मवर्याः एतेभ्यः भूयो भूयः नमांसि धन्यवादाः च। इतः परं भवन्तः सर्वे जानन्ति यद् प्रत्येकस्मिन् कार्यक्रमेषु यासाम् उपस्थितिः भवति तादृश्यः अस्माकं मातृवत्सलाः केल्कर महाभागाः एतासां कृतेपि भूयो भूयः नमांसि प्रणमामि अथ च धन्यवादान् वितनोमि। अग्रे अस्माकम् अत्यंत सरलाः सन्ति मानसमूर्धन्याः अस्माकं तिवारीवर्याः उपाध्यक्षाः अस्माकं छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य एतेभ्यः भूयो भूयः नमांसि धन्यवादान् च वितनोमि। इतः परम् अग्रे अस्माकं जामवन्त इव अस्मान् समुद्बोधयन्ति अथ च प्रेरयन्ति अस्माकं श्रीमन्तः धीमन्तः आचार्याः महेश्वर्याः सन्ति। एतेभ्यो नमो नमः प्रणमामि हार्देन धन्यवादं च वितनोमि। अग्रे अस्माकं ये संयोजकाः सन्ति मित्रमणयः अहर्निशं छत्तीसगढ़े कथं संस्कृतस्य प्रचारः भवतु सर्वे जानीयुः संस्कृतं शास्त्र परंपरा कथम अग्रे भवेत् इत्येतेषां कृते अहर्निशं कार्यरताः सन्ति अस्माकं मित्रमणयः वैयाकरणाः मनीषवर्याः एतेभ्योऽपि धन्यवादान् वितनोमि। अग्रे अस्माकं ये अस्माकं 15 दिवसात्मक यद् कार्यक्रमः आसीत् तस्य धूरी रूपेण आसन् विविध प्रतियोगितासु प्रतिभागी विद्यार्थिभ्यः विजेतृभ्यश्च धन्यवादं वितनोमि तथा च हार्देन शुभकामनाः सन्ति एतेभ्यः। इतः परम् अस्माकं येन विना
कार्यक्रमः अग्रे न गच्छति तादृशाः समेषां कृते सभाध्यक्षाः भवतु, अतिथयः भवन्तु, अथ च किं वा धन्यवादं यः वितनोति सर्वेभ्यः ये श्लोकमाध्यमेन कवितामाध्यमेन परं सुमधुरस्वरेण सञ्चालयन्ति सन्ति अस्माकं पाण्डेवर्याः, एतेभ्योऽपि भूयो भूयः धन्यवादाः। अग्रे अत्र अस्माकं अस्यां सभायां विराजमानाः सन्ति वर्षा DR महोदय, उर्मिला भगिनी, हेमलता भगिनी, निर्मला भगिनी, नीतू भगिनी, अथ च अस्माकं मित्रमणयः किं नाम मध्यप्रदेशात् समागताः अस्माकं रूपेश द्विवेदी वर्याः, अथ च दुर्ग जिलातः संयोजकाः सन्ति, मुख्य कार्यकर्तारः सन्ति अस्माकं हेमंत शर्मा महोदयाः, अथ च अस्माकं मित्रमणयः अत्र विराजन्ते मुकेश चौबे वर्याः, अस्माकं संस्थानस्य संगठन मंत्रिणः सन्ति, इतोपि प्रत्येकस्मिन् कार्यक्रमे ये आयान्ति चुवालाल महोदयाः, पिंटू महोदयः, अथ च अत्र आमुखपटले लिखितमस्ति हे इति, एतेभ्यः अपि भूयो भूयः धन्यवादान् वितीर्य विरमामि। धन्यवादाः। बहु सुन्दरम् आचार्याः आदरणीयाः संस्थानस्य शिक्षा समितेः निदेशक महोदयाः भवद्भ्यः बहु सुन्दरं धन्यवाद ज्ञापनं विहितम् एवं सारगर्भितरूपेण अत्रत्याः सर्वेपि तावत् सदस्याः सम्मान्याः पदाधिकारिणः अत्र वर्णिताः भवद्भिः इति कृत्वा भवद्भ्यः पुनश्च भूयो भूयः धन्यवादाः। एवं मन्ये अयं महान् कार्यक्रमः यः तावत् 5-10 दिवसात्मकः कार्यक्रमः भवद्भिः परिकल्पितः। अत्र विशिष्य अभिनन्द्यन्ते अस्माभिः सर्वैः अस्मन् मित्रमणयः संस्थान सचिवाः ये अत्र सर्वान् तावत् समायोजितवन्तः डॉक्टर मनीष शर्मा महाभागाः, एतेभ्यः तावत् अतीव धन्यवादाः हृदयेन सन्ति, यतोहि एतादृशानां बृहत्तम कार्यक्रमाणां समायोजनं एतावत् व्यस्ततायां सत्यां यतोहि कश्चिदपि कार्यक्रमः मन्ये तथा भूतः भवति चेत् बहूनि दिनानि गच्छन्ति, तर्हि तस्य प्रारूपकल्पनमेव तावत् स्वस्मिन् विषये अतीव कठिनं भवति, किन्तु एतत् सर्वं विधाय सर्वस्य कार्यक्रमस्य प्रारूपः भवद्भिः सर्वैः परिकल्पितः। अस्मभ्यमपि अवसरं तत्र भवन्तः दत्तवन्तः। यथा कथञ्चित् वस्तुतः अहम् आगन्तुं मम इच्छा आसीत् प्रत्येकस्मिन् दिवसे, किन्तु व्यस्ततावशात् विद्यालये इदानीम् अर्धवर्षीय परीक्षा कार्यक्रमः अपि चलति, तदर्थम् अहं न तावत् समागतवान्, किन्तु तथापि प्रयासं कृत्वा अद्य पुनः एकस्मिन् दिवसे तावत् समायोजनम् अत्र जातं। भवद्भ्यः एतदर्थं हृदयेन धन्यवादाः। एवं पुनः कार्यक्रमः सम्पूर्णतां याति इति कृत्वा अस्मिन्नेव क्षणे एकः श्लोकः मया अस्मिन् सन्दर्भे विरचितः। तद् श्लोकम् उक्त्वा पुनः शान्तिमन्त्रेण कार्यक्रमस्य सम्पूर्तिः भविष्यति। अहं वदामि। पुण्ये श्रावणमासि पक्षतिथिथे, पक्षतिर्नाम प्रतिपदा, पुण्ये श्रावणमासि पक्षतिथिथेरेवं विधः पूर्णताम् याति हैव महोत्सवो निगदितः पुण्यप्रदस्तोत्सवः। इत्थं पञ्चदशैर्दिनैरथ पुनः यः पूर्यते देव भो मांगल्याय भवत्वथो प्रविहितः कार्यक्रमो वै सतां मांगल्याय भवत्वथ प्रविहितः
कार्यक्रमो वै शताम् अयं कार्यक्रमः अयं महोत्सवः सतां माङ्गल्याय भवतु इति अभ्यर्थना वर्तते अस्मिन् पद्ये। एवम् इति कृत्वैव पुनः सर्वेषाम् अभिनन्दनं वन्दनं कार्यक्रमस्य इदानीं सम्पूर्तिः अस्तु। शान्तिमन्त्रेण वयं कार्यक्रमस्य सम्पूर्तिं एतस्मात् कुर्मः। प्राक् अहं किमपि वदामि। अस्तु अस्तु, स्वागतं यतोहि आचार्य। 15 दिवसात्मकः संस्कृतमहोत्सवः अद्य सम्पूर्णतां याति इति मम मनसि दुःखमपि मे प्रतिभाति। यतोहि 15 दिवसात्मको अयं संस्कृतकालः अस्माकं कृते एवं भवति स्म। अद्य अयं कार्यक्रमः जातः, श्वः कार्यक्रमः भविता, अनन्तरम् एतत् कार्यक्रमं जातं, पुनः अग्रेपि कथं करणीयम् एतत् तत्र समायोजनं वयं कुर्मः। मम मनसि एवं प्रतिभाति यत् अहं प्रतिदिनं तत् सर्वम् आचरामि यथा शक्यं, तथापि वेगः आसीत् एवं एतत् एवं करणीयमिति। एतत् सर्वम् अहं स्वयमेव 15 दिवसात्मक संस्कृत महोत्सवान्तर्गते अनुभूतमेव सम्यक्तया। तस्मादेव अहं कथयामि, न केवलम् अयं 15 दिवसात्मकः कालः अस्माकं कृते एव वर्तते, अपि तु सर्वस्मिन्नपि काले यावत् शक्यं यदि भवन्तः सर्वेपि एवमेव तदनुगुणेन कार्यं सर्वेपि वयं करिष्यामः चेत् मन्ये छत्तीसगढ़ संस्कृत शिक्षा सेवा संस्थानस्य लक्ष्यं वर्तते, यदुद्देश्यं वर्तते, तस्य प्राप्तिः भवितुमर्हति। अतएव अहम् अत्यन्त सहृदयेन कष्टव्यथित मनसा अहं वदामि यत् वयं संस्कृत शिक्षकाः, किन्तु तादृशाः संस्कृत शिक्षकाः संस्थानस्य कार्यक्रमस्य पृष्ठे नानुगच्छन्ति इति महान् दुःखस्य आशयः। किन्तु 15 दिवसात्मक संस्कृत महोत्सवस्य इयं परिकल्पना छत्तीसगढ़ राज्यस्य कृते एव वर्तते इति तु न, अपि तु सम्पूर्ण भारतस्य, अपि तु ये देशेभ्यः विदेशेभ्यः निवसन्ति तेभ्यः सर्वेभ्यः अत्र समाहुताः आचार्याः सन्ति, तेषां समेषां कृते वर्तते। अतएव अहं समेषां संस्कृतानुरागिणां शिक्षकाणाम्, अस्माकं सहकर्मिणाम्, आयोजन समितीनाम्, अथ च ये प्रत्यक्ष परोक्ष रूपेण अत्र साहाय्यं कृतवन्तः, यथा संचालनं कृतवन्तः, अन्येपि बहुविध कार्यक्रमेषु तेषाम् उपस्थितिः जाता, तेषां समेषाम् अहं संस्थान पक्षतः व्यक्तिगत पक्षतश्च सश्रद्धं कार्तज्ञं बिभर्मि। यतोहि भवतां समेषां समुदायेन एतादृशः कार्यक्रमः इदानीं सफलीभूतः। इतोपि अस्माकं ये प्रेरणास्पदाः छात्राः सन्ति, अन्येपि ये संस्कृतानुरागिणः, तेषां समेषामपि धन्यवादार्हाः सन्ति येषाम् अत्र उपस्थितिः जाता। सर्वेषां छात्राणां प्रमाणपत्राणि च इतः गमिष्यन्ति। भवताम् ईमेल माध्यमेन तत्सर्वं भवन्तः प्रतिभागिरूपेण ये छात्राणां, येषां छात्राणां प्रथमं द्वितीयं तृतीयं वा स्थानं नैव प्राप्तवन्तः ये छात्राः, तेषामपि प्रतिभागिरूपेण संस्कृत महोत्सवस्य प्रमाणपत्राणि ते प्राप्स्यन्ति, तेषाम् अत्र उपस्थितिः वर्तते। इतोपि येषां स्थानं प्राप्तं वर्तते, येषां स्थानं च प्रदत्तं वर्तते, तेषां कृते तु विशिष्ट यथा योग्य पुरस्कारं निर्धारितं, तदनुगुणेन विद्यालये महाविद्यालये वा तत्र संस्थान पक्षतः वयं प्रेषयिष्यामः। अतएव पुनः अहं सकार्तज्ञम् अत्र भवद्भिः सर्वैः सह धन्यवादं वितनोमि यत् भवन्तः अत्र समाहुताः। सर्वेपि आचार्याः, अन्येपि संस्कृतानुरागिणः संस्थानेन आत्मानं योजयतु इति मम एकं निवेदनम् अस्ति। तद् निवेदनं स्वीकृत्य संस्थानस्य विविध कार्यक्रमेषु आत्मानं स्वीकुर्वन्तु।
cg.in इत्यादि विषयेषु गत्वा यूट्यूब इत्यादि क्षेत्रेषु गत्वा स्वकीयं पत्रव्यवहारं च कृत्वा भवन्तः स्वकीयं वार्तालापं कर्तुं शक्नुवन्ति। अधुना पौनः पौन्येन प्रणतिपुरस्सरं सर्वान् प्रणमामि, धन्यवादं विज्ञापयामि च। नमस्कारः। धन्यवादाः आदरणीय सचिववर्याः मित्रमणयः। अस्तु, इदानीं तावत् भवन्तः यद् भावम् अद्य व्यक्तीकृतवन्तः तदतीव अनिवार्यं वर्तते, तस्य अतीव अनिवार्यता अस्ति, यतोहि सर्वेषां हार्दिक साहाय्येनैव किमपि सम्यक्तया भवितुं शक्नोति। तदर्थं सर्वैः प्रयत्नः अवश्यं कर्तव्य एव इति धिया कार्ये कृते एव तावत् किमपि कश्चित् लाभविशेषः एवम् अस्माकम् उद्देश्यस्य साफल्यमपि तेनैव भवितुम् अर्हति। अस्तु, भवद्भ्योऽपि धन्यवादाः। पुनः सर्वेषाम् अभिनन्दनं विधाय इदानीं मन्ये कार्यक्रमोऽयं पूर्णतां याति। सर्वे शान्तिपाठद्वारा कार्यक्रमस्य सम्पूर्त्यर्थं प्रार्थनां कुर्वन्तु। ॐ सर्वे सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, शान्तिः।